श्रावयन्नवेशयन्नवेशयाः श्राणवो श्रादौ हड्भोर्नमो नमः। स्वेन्द्रमर्गन्नाशिरोः आदहों शब्ददोः जिगोदवादष्टदीर्हायश्वपञ्चदे महित्वदाः उपदाक्षणादवसृणं मृत्योः यज्ञरूपाक्षणादाः नमो नमः। अग्नेः भूः स्वाहा, अग्नेहेदं नमः भुवः स्वाहा, वादवेदं नमः स्वस्वाहा, सूर्यादं नमः भूर्भुवः स्वस्वाहा, न प्रजापतदेहं इदं नमो नमः। श्रीन्द्रमृगन्नाक्षरः अग्निमध्यदेशिनः गं गणपतये स्वाहा, ॐ गं गणपतये स्वाहा, ॐ गं गणपतये स्वाहा, ॐ गं गणपतये स्वाहा, ॐ गं गणपतये स्वाहा। ॐ गणानां त्वा गणपतिं ममामवेगवङ्गवीनाम् उपवस्त्रपट्टमोहं जेठराजं ब्रह्मणा ब्रह्मणस्पदः आनशृण्वन्नूतपश्रितः गणो। ॐ श्रीमहागं गणपतये स्वाहा, मगागणपतये कितोऽहम्। ॐ गणानां त्वा गणपतिं ममामकेकवङ्गवीनाम् उपवस्त्रपट्टमोह जेठराजं ब्रह्मणा ब्रह्मणस्पदः आनशृण्वन्नूतपश्रितः गणो। ॐ श्रीमगा विनायकருக்கு அப்படியே காமிச்சிருக்காங்க. सर्वस्यां दीनः सर्वदीनाः शरणमेव दीनाः आप्नोदेहं शरवागुं जयतीहेहं प्रदक्षादिकर्पूरनीराञ्जनज्योतिषं दर्हयद्वाः। नमः। ॐ नमो भ्रातवतते नमः, नमः प्रथमवदते नमः, नमस्ते नमः, एकदन्तादे नमः, विघ्नविनाशिने नमः, शिवरुदादे नमः, श्रीवरदमूर्तये नमो नमः। शुद्धिबुद्धिबलवामिकासमेतायाः प्रसन्नमगाराजकं गणपतये नमो नमः। सुगन्धधूपमाग्रापयामि इति नानाविधः दिव्यप्रेमलपत्रपुष्पाण्यो समर्पणामि नमः। ரெண்டு பேரும் சேர்ந்து காமிங்க. हरिवां जगत्कृप्यमारूढं सुगन्धसुमनोहरम् आग्नेयः सर्वदेवानां धूपोदं मृतगर्भदाः धूपमाग्रापयामि धूपानन्द्र आचमन्यं समर्पयामि नमः। गं गणपतासनाय नमः। कदलीफलं च नारिकेल गण्डद्वयानि ताम्बूलं च महादेवेतां निवेदयामि। ॐ भूर्भुवस्वरः ॐ भूर्भयामि। स्तोत्रस्नानं समर्पयामि। स्नानानन्तर आचमन्यं समर्पयामि। वस्त्रउपवेदार्धनानक्षदान्यं समर्पयामि। परिमलगन्धां धारयामि। गन्धस्वरेरुद्राजनमगा कुङ्कुमान्यं समर्पयामि। पुष्पामालिकमध्येषु पुष्पैः सम्पूजयामि। ॐ श्रीवं वरुणाय नमः, ॐ प्रदेवसे नमः, ॐ शरोगिणे नमः, ॐ पामपते नमः, ॐ गजवागनाय नमः, ॐ वासकस्ताय नमः, ॐ जलाधिपतये नमः, ॐ चित्तशृङ्गात्मनाय नमः, ॐ मगरो भवन्ये नमः, गङ्गादि नमः, यमुनादि नमः, कोटावर्गे नमः, तुङ्गभद्रादि नमः, जननी गर्भण्ये नमः, शमत्रकामाय नमः, सप्तनगदेवताभ्याय नमः। ॐ श्रीमं वरुणाहणाय नमो नमः इति नानाविधः दिव्यप्रमणपत्रपुष्पाण्यो समर्पयामि नः। आचार्याः द्रवमट्टं विदायाः पक्षं योगामृणीमः कालं विज्ञाय कालमग्नपतते द्वैभिः स्वस्तिरस्तु नः स्वस्तिर्मानसेभ्यः ऊर्ध्वं जगादमेधस षण्णोऽस्तुद्युपपदः चन्द्रहुत्पद। ॐ शान्तिः शान्तिः शान्तिः। हिरण्यवर्णः सुतयः पावकाजासजातकक्षभोजा सुन्दरः अग्निन्याग्रमं गतिरेवरोपास्तानापसर्गश्रोणाभवन्तु। कदलिमरादो श्रीमन्यदाक्षरीणाम् अमृतमहानिवेदनं च निवेदयामि। ओम्भोर्भुवस्वरोः ओम्भोर्भुवस्वरोम्भोर्भुवस्वरोऽहं रक्षपदवरेण्योः भृगो देवस्य धीमहि यो न प्रचोदयात्। ॐ वैश्वानराय विद्महे लालीलदाय धीमहि तन्नोऽग्निः प्रचोदयात्। यत्ते अग्निः यदहं संवृतः राजस्वतः अग्निमुक्तदाः धीमहे अग्निहोत्राणाः यदहं संवृत्योः अग्नयेः त्वां धीमहे। अग्निस्थानेशोः संगुह्यात् ब्रह्मणे नमः। शरणपुरुषात्मना नमः। प्रपञ्चकालात्मनायाः अग्नेः सुप्तदोः जगोदवादर्शदः अग्नेहं प्रदट्टापयामि। शिवाग्नये इतं नमः। भूस्वाहाग्नेयतं नमः, भुवस्वाहा वादवेदं नमः, स्वस्वाहा सूर्यादं नमः, भूर्भुवस्वस्वाहा अग्नप्रजापतये इतं नमः। द्रवं योः आचार्याः संगुह्यात् काष्ठमापूर्याः द्रवमृतं विधाय परिशेषेण परिकल्पयेत्। ब्रह्मणे नमः। शनकाय नमः। उग्ररूपात्मनाय नमः। रुद्राय नमः। नमः। ॐ नमो व्रातपतवे नमः। नमः प्रथमपदवे नमः। नमस्ते स्तलम्बोदराय नमः। एकदन्ताय नमः। विघ्नविनाशिने नमः। शिवरुदाय नमः। श्रीवरदमूर्तये नमो नमः। शुद्धिबुद्धिबलवामिका समेताय प्रसन्नमगाराजकं गणपतये नमो नमः। सुगन्धधूपमाग्रापयामि इति नानाविधः दिव्यप्रेमलपत्रपुष्पाण्य समर्पणामि नमः। ரெண்டு பேரும் சேர்ந்து காமிங்க. हरिवां जगत्द्रव्यमारूढं सुगन्धसुमनोहरम् आनेयः सर्वदेवानां धूपोदं पृथगर्खदा धूपमाग्रापयामि धूपानन्द्र आचमन्यं समर्पयामि नमः। गं गणपतासनाय नमः। कदलीफलं च नारिकेल गण्डद्वयानि ताम्बूलं च महानिवेदनं निवेदयामि। ॐ भूर्भुवस्वरः ॐ भूर्विनायकाय स्वाहा। ॐ ज्ञानविनायकाय स्वाहा। ॐ कर्पूरविनायकाय स्वाहा। ॐ धूम्रविनायकाय स्वाहा। ॐ षडग्धाकं गणपतये नमो नमः स्वाहा। मकाकं गणपतासनाय नमः। मालामन्त्रमध्याक्षरः जगपयामि स्तोत्रस्नानं समर्पयामि स्नानानन्तर आचमन्यं समर्पयामि वस्त्रवेदार्धनानक्षतान्यं समर्पयामि परिमलगन्धां धारयामि गन्धस्वरग्राजुनमगा कुङ्कुमान्यं समर्पयामि पुष्पामालिकमध्येषु पुष्पैः सम्पूजयामि। ॐ श्रीवं वर्णाय नमः। ॐ प्रदेवसे नमः। ॐ शरोगिणे नमः। ॐ पामपते नमः। ॐ गजवागनाय नमः। ॐ वासकस्ताय नमः। ॐ जलाधिपतये नमः। ॐ चित्तशृङ्गात्मनाय नमः। ॐ मगरोपवन्ये नमः। गङ्गादि नमः। यमुनादि नमः। कोटावर्गे नमः। तुङ्गभद्रादि नमः। जननीगर्भण्ये नमः। शमत्रकामाय नमः। सप्तनददेवताभ्याय नमः। ॐ श्रीमं वर्णाहनाय नमो नमः इति नानाविधः दिव्यप्रमलपत्रपुष्पाण्य समर्पयामि नः। आचार्याः ध्रुवमुट्टिं विदायाः तक्षं यो न वृणीमः कालं विज्ञाय कालमग्नपतते द्वैः स्वस्तिरस्तु नः स्वस्तिर्मानसेभ्यः ऊर्ध्वं जगादमेधस षण्णोऽस्त्वद्युपपदः चन्द्रवुत्पद। ॐ शान्तिः शान्तिः शान्तिः। हिरण्यवर्णः सुतयः पावकाजासजातकक्षभोजा सुन्दरः अग्निन्यागर्भं गतिरेवरूपास्तानापसर्गश्रोणाभवन्तु। तदामदवनं ध्यायते वर्णमधुराशना वर्णाहनाय नमः। विचतोकाय नमः। नेत्रभ्यो नमः। मुलेन वाज्ञाः यही गच्छ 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 श्रावय श्रावय नवेदय नवेदय सुष्टानिको श्रादवो नमो नमः। अवाहने स्थापन निदान निरोधनः अवकुण्ठन दिग्बन्धन देनो ध्यानत्रिये त्रिशूल आत्मनमस्कारमुद्रदां करुष्य पाद्यानात्मनानन्तरमर्ततो मम वर्णाय नमः। पादयोपाद्यं समर्प ब्रह्मस्थानकृतात्मनाय नमः। ब्रह्मणेः नमो नमः। श्रवण्याक्षरेण अर्थसरेण संस्थाभ्याः आचार्यः नमो ॐ जिगित्वात् आजपात्रेण सम्पूज्यात्। ॐ अग्निमध्येषोः गं गणपतये नमो नमः। ॐ गणानां त्वा गणपतिं ममामदेकमन्दवीनां मुखवस्त्रवट्टमोः जयराज ब्रह्मणाः ब्रह्मणस्पदः मानशृण्वन्मूलपश्रितः तनोः। ॐ श्रीमकागं गणपतये स्वाहा। मकागं गणपतये गतोऽहम्। ॐ गणानां त्वा गणपतिं ममामगेकमङ्कवीनां मुखवस्त्रवट्टमोः जयराज ब्रह्मणां ब्रह्मणस्पदः मानशृण्वन्मूलपश्रितः तनो। ॐ श्रीमकागं गणपतये स्वाहा। मकागणपतये गतोऽहम्। ॐ गणानां त्वा गणपतिं ममामगेकमङ्कवीनां मुखवस्त्रवट्टमोः जयराज ब्रह्मणां ब्रह्मणस्पदः मानशृण्वन्मूलपश्रितः तनो। ॐ श्रीमहागं गणपतये स्वाहा। मकागणपतये गतोऽहम्। ॐ नमो गणाधिपतये नमो गणपतये नमो प्रदम्पतये नमस्ते स्तलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा। ॐ नमो गणाधिपतये नमो गणपतये। नवप्रदं वदते नमस्ते अस्तलम्बोदराय एकदन्ताय विघ्नविनाशिने सुभद्राय श्रीवरदमूर्तये नमो नमः स्वाहा। ॐ नमो व्रातपतये नमो गणपतये नमः प्रदं वदते नमस्ते अस्तलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुदाय श्रीवरदमूर्तये नमो नमः स्वाहा। ॐ नमो व्रातपतये नमो गणपतये नमः प्रदं वदते नमस्ते अस्तलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुदाय श्रीवरदमूर्तये नमो नमः स्वाहा। अग्नेः ॐ शुं शुमुकार स्वाहा। अग्नः प्रजापतये इदं नमः। அந்த நெல் பொரி எடுத்துக்கோங்க, அது கீழே வச்சிருங்க, நீங்க வச்சுக்கோங்க. ஃபர்ஸ்ட் கொடுங்க. श्रीमन्नांशलीनः शुमकस्यैकदन्तश्च कपिलो गजकर्णः लम्बोदरश्च विकटो विघ्नराजो विनायकः धूमकेतो विनादक्षो बालचन्द्रगजाननः. உள்ள ஸ்லோகா சொல்றப்ப சேர்த்துவாங்க. हरे भोहं गणानां त्वा गणपतिं ममामकेकं कवीनाम् उपमश्रवणमोहं ब्रह्मणां ब्रह्मणस्पदः आनन्दमन्नोदवश्रितः दिनम्. ॐ श्रीमहागणपतये स्वाहा. மகாகணபதயே யதோஹம். நீங்க கயிறு இருந்தா பூசணிக்காய் அதுக்கு ரெடி பண்ணிருக்கீங்களா? கரியா? கயிறு. கட்டிட்டீங்களா? கட்டி. சரிங்க. கறி மட்டும் நான் இதுல இருந்து எடுத்து கொடுக்குறேங்க, போட்டு வச்சு கட்டி விட்டுருங்க. சரிங்க. हरिः ॐ गणानां त्वा गणपतिं नमामहे कविं कवीनामुपमश्रवणमोहं जेठराजं ब्रह्मणाः ब्रह्मणस्पदः आनशृण्वन्नोदवश्रितः दया. ॐ श्रीमहागं गणपतये स्वाहा. महागणपतये कृतोः. ॐ सुमकस्यैकदन्तश्च कपिलो गजकर्णः लम्बोदरश्च विकटोः विघ्नराजो विनायकः धूमकेतो गणाध्यक्षोः बालचन्द्रगजाननः सम्पकर्णो नीरम्बस्कन्दपूर्वजः षोडशहैतानि नामानि शून्यामहे विद्यारम्भ विवाहत्साः प्रवेश प्रवेशः निर्विघ्नमे तदादोः सङ्ग्रमेव दैवतेनाः विघ्नदा नचात्मना नमो नमः स्वाहा। ॐ शं शुमुखाय स्वाहा। ॐ एकदन्ताय स्वाहा। ॐ कपिलाय स्वाहा। ॐ गजकर्णिकाय स्वाहा। ॐ लम्बोदराय स्वाहा। ॐ विकटाय स्वाहा। ॐ विघ्नराजाय स्वाहा। ॐ गणाध्यक्षाय स्वाहा। ॐ बालचन्द्राय स्वाहा। ॐ गजाननाय स्वाहा। ॐ अग्रतुण्डाय स्वाहा। ॐ शूर्पकर्णाय स्वाहा। ॐ हेरम्बाय स्वाहा। ॐ स्कन्दपूर्वजात्मनाय स्वाहा। ॐ कुमारगुरवे स्वाहा। शिवसुब्रह्मण्याय मध्याक्षरः अकोरयमूर्तं मध्यरूपाक्षणदेन सन्मगदेन माताबिन्दगणदेन सदाक्षरज्ञपुरुषाणनादि नमो नमः स्वाहा। अग्नमूर्तये अन्यपरिशीलनपदे। ॐ श्रीं ईशान।